चतुर्थोऽध्यायः द्वितीयः पादः चतुर्थोऽध्यायः द्वितीयः पादः चतुर्थोऽध्यायः द्वितीयः पादः तेन रक्तं रागात् तेन रक्तं रागात् लाक्षारोचनाट्ठक् लाक्षारोचनाट्ठक् नक्षत्रेण युक्तः कालः नक्षत्रेण युक्तः कालः लुबविशेषे संज्ञायां श्रवणाश्वत्थाभ्यां संज्ञायां द्वन्द्वाच्छः दृष्टं साम वामदेवाड्यड्यौ परिवृतो रथः पाण्डुकम्बलादिनिः द्वैपवेय्याग्रादै कौमारापूर्ववचने तत्रोद्धृतमुमत्रेभ्यः स्थण्डिलाच्छैतरिव्रते संस्कृतं भक्षाः शूलो खाद्यत् दध्नष्ठक् उदश्वितोऽन्यतरस्यां क्षीराढ्ढै सास्मिन् पौर्णमासीति आग्रहायण्यश्वत्थाट्ठक् विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः सास्य देवता कस्येत् शुक्राद्घन् अपोनप्रपान्नत्रिभ्यां गः छ च महेन्द्राद्घाणौ च सोमाट्यन् वायुवृतपितृषसोयत् द्यावा पृथ्वीषुनासीरमरुत्वदग्नि सोमवास्तोष्पतिगृहमेधाच्छ च अग्नेर्ढक् कालेभ्यो भववत् महाराजप्रोष्ठपदाट्ठै पितृव्यमातुलमातामहपितामहाः तस्य समूहः भिक्षादिभ्यो गोत्रोक्षोष्ट्रोरभ्रराजराजन्यराजपुत्रवत्समनुष्याजाद्वै केदाराद्यै च ठैकवचनश्च ब्राह्मणमाणववाडवाद्यन् ग्रामजनबन्धुभ्यस्तल् अनुदात्तादेरै खण्डिकादिभ्यश्च चरणेभ्यो धर्मवत् अचित्तहस्तिधेनोष्ठक् केशाश्वाभ्यां यै छावन्यतरस्यां पाशादिभ्यो यः खलगोरथात् इनित्रकट्यचश्च विषयो देशे राजन्यादिभ्यो वै भौरिक्याद्येषु कार्यादिभ्यो विधल्भक्तलौ सोऽस्यादिरिति छन्दसः प्रगाथेषु संग्रामे प्रयोजनयोद्धृभ्यः तदस्यां प्रहरणमिति क्रीडायां नः घयः सास्यां क्रियेति यः तदधीते तद्वेद तदधीते तद्वेद ऋतो
क्रतोक्थादिसूत्रान्ताट्ठक् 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 क्रमादिभ्यो वन् क्रमादिभ्यो वन् अनुब्राह्मणादिनिः अनुब्राह्मणादिनिः वसन्तादिभ्यष्ठक् वसन्तादिभ्यष्ठक् प्रोक्ताल्लुक् प्रोक्ताल्लुक् सूत्राच्चकोपधात् सूत्राच्चकोपधात् छन्दो ब्राह्मणानि च तद्विषयाणि तदस्मिन्नस्तीति देशे तन्नाम्नि तेन निर्वृत्तं तस्य निवासः अदूरभवश्च ओरै मतोश्च बह्वजङ्घात् बहुवचः कूपेषु उदक्च विपाशः संकलादिभ्यश्च स्त्रीषु सौवीरसाल्वप्राक्षो सुवास्त्वादिभ्यों रोणी कोपधाच्च मुञ्छन्कटजिरसिनिरणैन्यैयफक्फ्यैयकट्टकोरीहणकृशाश्वर्ष्य कुमुदकाशतृणप्रेक्षाश्मसखिसङ्काशबलपक्षकर्ण सुतङ्गमप्रगदन् वराह कुमुदादिभ्यः वैछन्कठजिलसे निरढय्ये जनपदे लुप् वर्णादिभ्यश्च शर्करायाव ठक् छौ च नद्यां मतुप् मध्वादिभ्यश्च कुमुदनडवेतसेभ्योऽड्मतुप् नडशादाड्वलच् शिखायावलच् उत्करादिभ्यश्चः नडादीनां कुक्च शेषे राष्ट्रावारपाराद्घकौ ग्रामाद्यखयौ कत्र्यादिभ्यो ढकै कुलकुक्षिग्रीवाभ्याश्वास्यलङ्कारेषु नद्यादिभ्यो ढक् दक्षिणापश्चात्पुरसस्त्यक् कापिष्याः ष्फक् रङ्कोरमनुष्येण च द्युप्रागपागुदक् प्रतीचोयत् कन्थायाष्ठक् वर्णौ वुक् अव्ययात्यप् ऐषमोह्याश्वसोऽन्यतरस्याम् तीररूप्योत्तरपदादय्यौ दिक्पूर्वपदार्थसंज्ञायां यः मद्रेभ्यों उदीच्य ग्रामाच्च बहुवचोन्तो दात्तात् प्रस्थोत्तरपदपलद्यादिकोपधादन् कण्वादिभ्यो गोत्रे इयश्च नद्वचः प्राच्यभरतेषु वृद्धाच्छः भवतष्ठक्षसौ काश्यादिभ्यष्ठञ्ठौ वाहीकग्रामेभ्यश्च विभाषोषीनरेषु ओर्देशेठै वृद्धात् प्राचां धन्वयोपधाद्वै प्रस्थपुरवहान्ताच्च रोपधेतोः प्राचां
तथेतोः प्राचां जनपदतदवध्योश्च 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 अवृद्धादपि बहुवचनविषयात् अवृद्धादपि बहुवचनविषयात् अवृद्धादपि बहुवचनविषयात् कच्छाग्निवक्त्रकर्तोत्तरपदात् कच्छाग्निवक्त्रकर्तोत्तरपदात् धूमादिभ्यश्च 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 नगरात् कुत्सनप्रावीण्ययोः नगरात् कुत्सनप्रावीण्ययोः नगरात् कुत्सनप्रावीण्ययोः अरण्यान् मनुष्ये अरण्यान् मनुष्ये विभाषा कुरु युगन्धराभ्यां विभाषा कुरुयुगन्धराभ्यां विभाषा कुरुयुगन्धराभ्यां मद्रवृज्योः कन् मद्रवृज्योः कन् कोपधादन् कोपधादन् कच्छादिभ्यश्च कच्छादिभ्यश्च मनुष्यतस्थयोर्वै मनुष्यतस्थयोर्वै अपदातो साल्वात् अपदातो साल्वात् गोयवाग्वोश्च गोयवाग्वोश्च गर्तोत्तरपदाच्छः गर्तोत्तरपदाच्छः गहादिभ्यश्च गहादिभ्यश्च प्राचां कटादेः प्राचां कटादेः राज्ञः क च वृद्धादकेकान्तखोपधात् वृद्धादकेकान्तखोपधात् कन्थापलदनगरग्रामहृदोत्तरपदात् कन्थावरदनगरग्रामहृदोत्तरपदात् पर्वताच्च विभाषा मनुष्ये विभाषा मनुष्ये त्रिकणपर्णाद् भारद्वाजे